ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतोमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम् हे धूम्रलोचनाशुत्वं ससैन्यपरिवारितः तमानय बलाद्दुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चिद्यदि वोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञाप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृत्तः 6 सहस्राणामसुराणां धृतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगात्तोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलाम्। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसाच्चकाराम्बिका ततः अधः क्रुद्धं महासैन्यमसुराणां तदाम्बिका ववर्षसायकैस्तीक्ष्णैस्तदा शक्तिपरस्वदैः ततो धुतसटत्कोपात् कृत्वा नादं सुभैरवम् पपातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यनाशेन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् केषाञ्चित् पाटयामासा नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरां शीकृतवान् पृथक् विच्छिन्नबाहु शिरशः कृतास्थेना तथा परे पपौ च रुधिरं कोष्ठादन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनम् बलं चक्षयुतं कृत्स्नं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामदाम्बिकाम्। ॐ